एकत्रिंशदुत्तरशततमः सर्गः। श्रीरामपट्टाभिषेकः। शिरस्यञ्जलिमाधाय कैकेय्यानन्दवर्धनः पभाषे भरतो ज्येष्ठं रामं सत्यपराक्रमं। पूजिता मामिका माता दत्तं राज्यमिदं मम, तद्ददामि पुनस्तुभ्यं यथा त्वमददा मम। धूरमेकाकिनान्यस्तमृषभेन बलीयसा, किशोरमत्कुरं भारं न वोढुमहमुत्सहे। वारिवेगेन महता भिन्नः सेतुरिवक्षरन्, दुर्बन्धनमिदं मन्ये राज्यच्छिद्रमसंवृतम्। गतिङ्खर इवाश्वस्य हंसस्येव च वायसः, नान्वेतमुत्सहे राम तव मार्गमरिन्दम। यथा चारोपितो वृक्षो जातश्चान्तर्निवेशने, महांश सुदुरारोहो महास्कन्धप्रशाखवान्। शीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन्, तस्य नानुभवेदर्थं यस्य हेतोः स रोप्यते। एषोपमा महाबाहो त्वमर्थं वेतुमर्हसि, यद्यस्यान्मनुजेन्द्रत्वं भक्तान् भक्त्यान्न शाधिः। जगदध्याभिषिक्तं त्वामनुपश्यतु सर्वतः, प्रातपन्तमिमादित्यं मध्याह्ने दीप्ततेजसं। तूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिस्वनैः, मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघव। यावदावर्तते चक्रं यावती च वसुन्धरा, तावत्त्वमिह सर्वस्य स्वामित्वमनुवर्तय। भरतस्य वचः श्रुत्वा रामः परपुरञ्जयः, तिथेति प्रतिजग्राह निशासादसने शुभे। ततः शत्रुघ्नवचनान् निपुणाः श्मश्रुवर्धकाः, सुखहस्ताः सुशीघ्राश्च राघवं पर्युपासता। पूर्वं तु भरते स्नाते लक्ष्मणे च महाबले, सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे। विशोधितजटस्नातश्चित्रमाल्यानुलेपनः, महार्हवसनो रामस्तुस्थौ तत्र श्रिया ज्वलन्। प्रतिकर्म च रामस्य कारयामास वीर्यवान्, लक्ष्मणस्य च लक्ष्मीवान् इक्ष्वाकुकुलवर्धनः। प्रतिकर्म च सीतायाः सर्वा दशरथस्त्रियः, आत्मनैव तदा चक्रुः मनस्विन्या मनोहरं। ततो वानरपत्नीनां सर्वासामेव शोभनं, चकारयत्नात् कौसल्या प्रहृष्टा पुत्रलालसा। ततः शत्रुघ्नवचनात् सुमन्त्रो नाम सारथिः, योजयित्वा विचक्राम रथं सर्वाङ्गशोभनम्। अर्कमण्डलसङ्काशं दिव्यं दृष्ट्वा रथोत्तमं, मारुरोह महाबाहो रामः सत्यपराक्रमः। सुग्रीवो हनुमांश्चैव महेन्द्रसदृशद्युति, स्नातौ दिव्यनिभैर्वस्त्रे जग्मतुः शुभकुण्डलौ। वाराभरणसम्पन्ना युयुस्ताः शुभकुण्डलाः, सुग्रीवपत्न्यः सीता च द्रष्टुं नगरमुत्सुकाः। अयोध्यायां तु शुचिवा राज्ञो दशरथस्य, ये पुरोहितं पुरस्कृत्य मन्त्रयामासुरर्थवत्। अशोको विजयश्चैव सुमन्त्रश्चैव सङ्गताः, मन्त्रयन् रामवृद्ध्यर्थं नगरस्य च। सर्वमेवाभिषेकार्थं जयार्हस्य महात्मनः, कर्तुमर्हसि रामस्य यद्यन्मङ्गलपूर्वकम् इति ते मन्त्रिणः सर्वे। सन्दिश्यते पुरोहितं नागरान्निर्ययुस्तूर्णं, रामदर्शनबुद्धयः हरियुक्तं सहस्राक्षो। रथमिन्द्र इवानघः प्रययौ रथमास्थाय, रामो नगरमुत्तमं चक्राह भरतो रश्मीन्। शत्रुघ्नश्छत्रमादते लक्ष्मणो व्यजनन्तस्य, मूर्ध्नि सम्पर्यवीजयत्। श्वेतं च बालव्यजनं चक्राह पुरतस्थितः, अपरं चन्द्रसङ्काशं राक्षसेन्द्र विभीषणः। ऋषिशङ्गैस्तदाकाशे देवैश्च समरुत्कणैः, स्तूयमानस्य रामस्य शुश्रुवे मधुरध्वनिः। ततः शत्रुञ्जयं नाम कुञ्जरं पर्वतोपमं, मारुरोह तेजा सुग्रीवः प्लवगर्षभः। नवनागसहस्राणि ययुरास्थाय वानराः, मानुषं विग्रहं कृत्वा सर्वाभरणभूषिताः। शङ्खशब्दप्रणादैश्च दुन्दुभीनां च निस्वनैः, प्रययौ पौरुषव्याग्रस्तां पुरीं हर्म्यमालिनीं। ददृशुस्ते समायान्तं राघवं स पुरःसरं, विराजमानं वपुषा रथेनाथिरथं। तदा ते वर्धयित्वा काकुत्स्थं रामेण प्रतिनन्दिताः। अनुजग्मुर्महात्मानं भ्रातृभिः परिवारितम्, अमात्यैर्ब्राह्मणैश्चैव तथा प्राकृतिभिर्वृतः। श्रिया विरुरुचे रामो नक्षत्रैरिव चन्द्रमाः, स पुरोगामिभिस्तूयैस्तालस्वस्तिकपाणिभिः। प्रव्याहरिद्भिर्मुदितैर्मङ्गलानि ययो वृतः। अक्षतं जातरूपं च गावः कन्यास्तथा द्विजाः, नरा मोदकहस्ताश्च रामस्य परतो ययुः। सख्यं च रामः सुग्रीवे प्रभावं चानिलात्मजे, वानराणां च तत्कर्म राक्षसानां च तद्बलं। विभीषणस्य संयोगमाचचक्षे च मन्त्रिणां, श्रुत्वा तु विस्मयं जग्मुः अयोध्यापुरवासिनः। द्योतिमाने तदाख्याय रामो वानरसंवृतः, हृष्टपुष्पजनकीर्णामयोध्यां प्रविवेशः। ततो ह्यभ्युच्छ्रयन् पौरापत्याकास्ते गृहे, ऐक्ष्वाकाधुषितं रम्यमाससाद पितुर्गृहम्। अथ ब्रवीद् राजपुत्रो भरतं धर्मिणां वरं, मर्तोपहितया वाचा मधुरं रघुनन्दनः।
पितुर्भवनमासाद्य प्रविश्य च महात्मनः कौसल्याञ्च सुमित्राञ्च कैकेयीमभिवाद्य च यच्च मद्भवनं श्रेष्ठं साशोकवनिकं महत् मुक्ता वैदूर्यसङ्कीर्णं सुग्रीवाय निवेदय तस्य तद्वचनं श्रुत्वा भरतः सत्यविक्रमः पाणो गृहीत्वा सुग्रीवं प्रविवेश तमालयं ततस्तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विविशो क्षिप्रं शत्रुघ्नेन प्रचोदिताः उवाच च महातेजाः सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापयं प्रभो सवर्णान् वानरेन्द्राणां चतुरोघटान् ददो क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान् यथा प्रत्यूषसमये चतुर्णां सागराम्भसां पूर्णैर्घटैः प्रतीक्षध्वं तथा कुरुतवानराः एवमुक्त्वा महात्मानो वानरा वारणोपमाः उत्पेतुर्गगनं शीघ्रं करुणानिलशीघ्रगाः जाम्बवांश्च सुषेणश्च वेगदर्शी च वानरः ऋषभश्चैव कलशान् जलपूर्णाननाथयन् नदीशतानां पञ्चानां जलं कुम्भेषु चाहरन् पूर्वात् समुद्रात् कलशं जलपूर्णामनथानयत् सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितं वृषभो दक्षिणात् तूर्णं समुद्रात् जलमाहरत रक्तचन्दनशाखाभिः संवृतं काञ्चनं घटं गवयः पश्चिमात् तोयमाजहारमहार्णवात् रत्नकुम्भेन महता शीतं मारुतविक्रमः उत्तराच्च जलं शीघ्रं करुणानिलविक्रमः आजहारस धर्मात्मा नलः सर्वगुणान्वितः ततस्तैर्वानरश्रेष्ठैरानीतं प्रेक्ष्य तज्जलम् अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्च निवेदयत् ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सह सीतन्निवेशयत् वसिष्ठो वामदेवश्च जाबालिरथकाश्यपः कात्यायनो सुयज्ञश्च गौतमवजयस्तथा अभ्यषिञ्चन्नरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेर्सहस्राक्षमसवो वासवै यथा ऋत्विग्भिर्ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रिभिस्तदा योधैश्चैवाभ्यषिञ्चस्ते सम्प्रहृष्टाः सनैगमैः सर्वौषधिरसैर्दिव्यैः दैवतैर्नभसि स्थितैः चातुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः ब्रह्मणा निर्मितं पूर्वं किरीटं रत्नशोभितम् अभिषिक्तः पुरायेन मानोस्तं दीप्ततेजसं तस्यान्ववाये राजानः क्रमाद्येनाभिषेचिताः सभायां हेमकृप्तायां शोभितायां महाजनैः रत्नैर्नानाविधैश्चैव चित्रितायां सुशोभनैः नानारत्नमये पीठे कल्पयित्वा यथाविधि किरीटेन ततः पश्चात् वसिष्ठेन महात्मना ऋत्विग्भिर्भूषणैश्चैव समयोक्ष्यतराघवः चत्रन्तु तस्य जग्राह शत्रुघ्नः पाण्डरं शुभं श्वेतं च वालव्यजनं सुग्रीवो वानरेश्वरा अपरञ्चन्द्रसङ्काशं राक्षसेन्द्रविभीषणः माल्यां ज्वलन्तीं वपुषा काञ्चनीं शतपुष्करां राघवाय ददो वायुः वासवेन प्रचोदितः सर्वरत्नसमायुक्तं मणिरत्नविभूषितं मुक्ताहारं नरेन्द्राय ददो शक्रप्रचोदितः प्रजगुर्देवगन्धर्वा ननृतश्चाप्सरो गणाः अभिषेके ततर्हस्य सदा रामस्य धीमतः भूमि सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवो राघवोत्सहे सहस्रशतमश्वानां धेनूनां च गवान् तथा ददो शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभः 30 कोटिर्हिरण्यस्य ब्राह्मणेभ्यो ददो पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः अर्करश्मिप्रतीकाशां काञ्चनीं मणिविग्रहां सुग्रीवाय सजं दिव्यां प्रयच्छन्मनुजर्षभः वैदूर्यमणिचित्रे च चन्द्ररश्मिविभूषिते वालिपुत्राय धृतिमानङ्गदायाङ्गदे ददौ मणिप्रवरजुष्टं च मुक्ताहारमनुत्तमं सीतायै प्रददौ रामश्चन्द्ररश्मिसमप्रभम् अरजे वाससी दिव्ये शुभान्याभरणानि च अवेक्षमाणा वैदेही प्रददौ वायुसूनवे अवमुच्यात्मनः कण्ठाद्धारं जनकनन्दिनी अवैक्षत हरीन् सर्वान् भर्तारञ्च मुहुर्मुहुः तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजां प्रदेहि सुभगे हारं यस्य दुष्टासि भामिनि तेजोधृतिर्यशोदाक्ष्यं सामर्थ्यं विनयोनयः पौरुषं विक्रमो बुद्धिर्यस्मिन्नेतानि नित्यदा तदो स वायुपुत्राय तं हारमसिते क्षणा हनुमांस्तेन हारेण शुशुभे वानरषभः चन्द्रां शुचय गौरेण श्वेताभ्रेण यथा चलः ततो द्विविधमैन्दाभ्यां नीलाय च परन्तवः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः सर्वे वानरवृद्धाश्च ये चान्ये वानरेश्वराः वासोभिर्भूषणैश्चैव यथार्हं प्रतिपूजिताः विभीषणोऽथ सुग्रीवो हनुमान् जाम्बवांस्तथा
सर्वे वानरमुख्याश्च रामेण क्लिष्टकर्मणा यथार्हं पूजिताः सर्वे कामैरत्नैश्च पुष्कलैः प्रहृष्टा मनसः सर्वे जग्मुरेव यथागतं नत्वा सर्वे महात्मानं ततस्ते प्लवगर्षभाः विशिष्टाः पार्थिवेन्द्रेण किष्किन्धामभ्यपागमन् सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं पूजितश्चैव रामेण किष्किन्धां प्राविशत्पुरीं विभीषणोऽसि धर्मात्मा सह तैर्नैरितर्षभैः लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्विभीषणः स राज्यमखिलं शासन् निहतारिर्महायशाः राघवः परमोदारो रराजा परया मुदा उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवत्सलः आतिष्ठ धर्मज्ञमया सहेमां गां पूर्वराजाद्धुषितां बलेन तुल्यं मया त्वं पितृभिर्धृताया त्वां युवराज्ये धुरमुद्वहस्व सर्वात्मना पर्यनुनीयमानो यदा न सौमित्रिरूपैति योगं नियुज्यमानोऽपि च युवराज्ये ततोऽभ्यषिञ्चद्भरतं महात्मा पौण्डरीकाश्वमेधाभ्यां माचपेयेन चासकृत अन्यैश्च विविधैर्यज्ञे रचयत् पार्थिवात्मजः राज्यं दशसहस्राणि प्राप्य वर्षाणि राघवः शताश्वमेधा नाजह्रे सदश्वान् भूरिदक्षिणा नाजानुलम्बबाहुः समहास्कन्दः प्रतापवान् लक्ष्मणानुचरो रामः पृथिवीमन्वपालयत् राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमं राज्ये बहुविधैर्यज्ञैः स स्वरुज्ञातिबान्धवैः न पर्यदेवन् विधवान् च व्यालकृतं भयम् न व्याथिचं भयं वापि रामे राज्यं प्रशासते निर्दस्युरभवल्लोको नानर्थः किञ्चिदस्पृशत् न च स्म वृद्धा बालानां प्रेतकार्याणि कुर्वते सर्वं मोदितमेवासीत् सर्वो धर्मपरो भवत् राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम् अस्मिन् वर्षसहस्राणि तथा पुत्रसहस्रिणः निरामया विशोकाश्च रामे राज्यं प्रशासते रामो राम इति प्रजानाम् अभवन् कथाः रामो भूतं जगदभूत् रामे राज्यं प्रशासते नित्यपुष्पा नित्यफलास्तरवः स्कन्धविस्तृताः काले वर्षी च पर्जन्यः सुखस्पर्शश्च मारुतः ब्रह्मणा क्षत्रिया वैश्याः शूद्रा लोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते तुष्टाः स्वैरेव कर्मभिः आसन् प्रव्रजा धर्मरता रामे शासति नानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत् धन्यं यशस्यमायुष्यं राज्ञां च विजयावहम् आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतं यः पठेत् शृणुयाल्लोके नरः पापाद् विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लाभते मनुजो लोके श्रुत्वा रामाभिषेचनं महीं विजयते राजा रिपुंश्चाप्यधितिष्ठति राघवेण यथा माता सुमित्रा लक्ष्मणेन च भरतेन च कैकेयी जीवपुत्रास्तथा स्त्रियः भविष्यन्ति सदानन्दाः पुत्रपौत्रसमन्विताः श्रुत्वा रामायणमिदं दीर्घमायुष्यविन्दति रामस्य विजयं चैव सर्वमक्लिष्टकर्मणः शृणोति य इदं काव्यमार्षं वाल्मीकिना कृतं श्रद्दधानो जितक्रोधो दुर्गाण्यतितारत्यसौ समागमं प्रवासन्ते लभते चापि बान्धवैः प्रार्थितांश्च वरान् सर्वान् प्राप्नुयादिह राघवात् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृण्वतां विनायकाश्च शाम्यन्ते गृहे तिष्ठन्ति यस्य वै विजयेत महीं राजा प्रवासी स्वस्तिमान् व्रजेत् स्त्रियो रजस्वला श्रुत्वा पुत्रान् सूयुरनुत्तमां पूजयंश्च पाठंश्चेममितिहासं पुरातनं सर्वपापैः प्रमुच्येत दीर्घमायुरवाप्नुयात् प्रणम्य शिरसा नित्यं श्रोतव्यं क्षत्रियैर्द्विजात् ऐश्वर्यं पुत्रलाभश्च भविष्यति न संशयः रामायणमिदं कृत्स्नं शृण्वतः पठतः सदा प्रीयते सततं रामः स हि विष्णुः सनातनः आदिदेवो महाबाहुर्हरिर्नारायणप्रभुः कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियश्च मुख्याः सुखमुत्तमञ्च श्रुत्वा शुभं काव्यमिदं महार्थं प्राप्नोति सर्वां भुवि चार्थसिद्धिम् आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं शुभञ्च श्रोतव्यमेतन्नियमेन सद्भिः आख्यानमोजस्करमधिकामैः एवमेतत् पुरावृत्तिमाख्यानं भद्रवस्तुवः प्रव्याहरतविस्त्रब्धं बलं विष्णुः प्रवर्धतां देवाश्च सर्वे तुष्यन्ति ग्रहणाच्छ्रवणात्तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा भक्त्या रामस्य ये च मां संहितां ऋषिणा कृतां लेखयन्ति च नरास्तेषां वासवस्त्रिष्टपे इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां चन्द्रिकायां संहितायां युद्धकाण्डे
श्रीरामपट्टाभिषेको नाम एकत्रिंशदुत्तरशततमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम। श्रीमद्वाल्मीकिरामायणे युद्धकाण्डः सम्पूर्णम्।